ीमन्नन्दयशोदाहृदय स्थितभाव तत्परो भगवान् पुत्रीकृतनिजरूपाः सुजयति पुरतः कृपालुर्बालकृष्णः कदमपि रिङ्गनमकरोदङ्गनगतजानुघर्षणोद्युक्तः कटितटकिङ्कनीजालस्वनशङ्कितमानसः सदा ह्यास्ते विकसितपङ्कजनयनः सदैव दूसराङ्ग परिगच्छति कटिभङ्ग प्रसरीकृत पाणियुग्माभ्याम् उपलक्षित दधि भाण्डः स्फुरति ब्रह्माण्ड विग्रहो भोक्ते मुष्टीकृत नवनीतः परमपुनीतो मुग्धभावात्मा नम्रीकृत विदुवदनः प्रकटीकृत चौर्य गोपन प्रयासः स्वाम्बोत्सङ्गविलासः क्षुदितः सम्प्रति दृश्यते स्तन्यादी सिंहन काकृति भूषण भूषितहृदयः सुशोभिते नित्यम् कुण्डल मण्डित गण्डः साञ्जनयनो निरञ्जनश्चेते कार्यासक्तय शोधा गृह कर्मण्यवरोदकः सदास्ते तस्यास्वान्तन विष्टप्रणय प्रभाजनो यतोऽयम् इत्थं वज्रपति तरुणी नमनीयम् ब्रह्म रुद्राद्रैः कमनीयं निज सूनं लालै यति स्म प्रत्यहम् प्रीत्या श्रीमद्वल्लभ कृपया विशदीकृतमेतदष्टकम् पठेद्यः तस्य दयानिधि कृष्णो भक्तिप्रेमै लक्षणः शीघ्रम् इति श्रीकृष्णदासकृतम् श्रीबालकृष्णाष्टकम्